व्यास उवाच तदेव देवी सदनम् मध्यभागे विराजते सहस्रस्तम्भ संयुक्ताश्चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डप संज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितान संयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यः समाः कान्त्या भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानाम् परितः काश्मीरवणिका स्मृता मल्लिका कुन्दवणिका यत्र पुष्कलका स्थिताः असंज्ञाता मृगमदैः पूरितास्तत्स्रवा नृप महापद्माटवी तद्वत् रत्नशोभान निर्मिता सुदारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिग्तटा वणिकानाम् सुगन्धैस्तु मणिद्वीपम् सुवासितम् शृङ्गारमण्डपे देव्यो गायन्ति विविधैश्वरैः सभासदो देववशा मध्ये श्रीजगदम्बिका मुक्तिमण्डप मध्ये तु मोचयद्यनिशम् शिव ज्ञानोपदेशम् कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षाविचिन्तनम् मन्त्रिणी सहिता नित्यम् करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्ति तत्त्वात्मकैः परैः शोभानैर्दशभिर्युक्तो मञ्चकोऽप्यति राजते ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते मञ्चकुराः प्रोक्ता पलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थम् द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायम् तदर्थाङ्गो महेश्वरः कन्दर्पदर्पणाशोद्यत् कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीति परशून् वरम् च निजबाहुभिः ददानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिः सुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रः शीतलद्युतिः वामाङ्गे सन्निषन्नास्य देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्ण काञ्चीदाम विराजिता तप्त काञ्चन सन्नद्ध वैदूर्याङ्गदभूषणा कनच्छ्रीचक्रताटङ्क विटङ्क वदनाम्बुजा ललाटकान्ति विभव विजितार्ध सुधाकरा बिम्बकान्ति तिरस्कारी रदच्छद विराजिता लसत्कुङ्कुम कस्तूरी तिलकोद्भासितानना दिव्यचूडामणिस्पार चञ्चच्चन्द्रक सूर्यका उद्यत्कवि समस्वच्छ नासाभरणबासुरा चिन्ता कलम्बित स्वच्छ मुक्ता गुच्छ विराजिता पाटीर पङ्क कर्पूर कुङ्कुमालङ्कृतस्तनी विचित्र विविधा कल्पा कम्बु सङ्काश कन्दरा दाडी मीपल बीजाप दन्त पङ्क्ति विराजिता अनर्घ्यरत्न घटित मुकुटाञ्चितमस्तका मत्तालिमाला विलसत् लकाढ्य मुकाम्बुजा कलङ्ककार्श्य निर्मुक्त शरश्चन्द्र निबानना जाह्नवी सलिलावर्त शोभिनाभिविभूषिता माणिक्य शकलाबद्ध मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकार नयनत्रय सुन्दरी कल्पिताश्च महाराग पद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्त रत्नकङ्कणशोभिता मणिमुक्ता सरापार लसत्पदकसन्ततिः रत्नाङ्गुलिप्रवितत प्रभाजाललसत्करा कञ्जुकी गुम्बितापार नाना रत्नतदिद्युतिः मल्लिका मोदितम् मिल्ल मल्लिकालिसरावृता सुवृत्त निबिडोत्तुङ्ग कुचभारालसा शिवा वरपाशाङ्कुशाभीति लसद्बाहु चतुश्चया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याज करुणामयी निज सल्लाप माधुर्य विनिर्भत्सित कच्छबी कोटि कोटि रवीन्दूनाम् कान्तिम् या बिभ्रती परा नाना सखीभिर्दासीभिस्तदा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात् परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिस्तथा पुष्टिर्कीर्तिः कान्तिः क्षमादयाम् बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैव्या व्यजिता च पराजिता नित्या विलासिनी दोग्ध्री त्वगो
घोरा मङ्गलानवा पीठशक्तय एतास्तु सेवन्ते याम् पराम्बिकाम् यस्यास्तु पार्श्वभागेस्तो निदीतौ शङ्खपद्मकौ नवरत्नवः नद्यस्तथा वै काञ्चनस्रवाः सप्तधातुवः नद्यो निधिभ्याम् तु विनिर्गताः सुधा सिन्वन्दगामिन्यस्ता सर्वा नृपसत्तम सा देवी भुवनेशानि तद्वामाङ्गे विराजते सर्वेशत्वम् महेशस्य यत्सङ्गादेव नान्यता चिन्तामणिगृहस्यास्य प्रमाणम् शृणु भूमिप सहस्रयोजनायामम् महान्तस्तत्प्रचक्षते तदुत्तरे महाशाला पूर्वस्माद्विगुणा स्मृताः अन्तरिक्षगतम् त्वेतन्निराधारम् विराजते सङ्कोचश्च विकासश्च जायतेऽस्य निरन्तरम् पटवत्कार्यवशतः प्रलये सर्जने तदा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दिदिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वास्तदा मृदवः पराः द्राक्षारसवः काश्चिज्जम्बूरसवः पराः आम्रेक्षूरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफला वृक्षा वाप्यः कूपास्तथैव च यदेश्च पानबलदा न्यूनम् किञ्चिदस्ति हि न रोगपलितम् वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यम् कामक्रोधादिकम् तथा सर्वे युवानः सस्त्रीका सहस्रादित्यवर्चसः भजन्ति सततम् देवीम् तत्र श्रीभुवनेश्वरीम् केचित् सलोकतापन्ना केचित् सामीप्यताम् गताः समश्चयस्थितास्तास्तु सेवन्ते जगदीश्वरीम् सप्तकोटि महामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकला साम्यावस्थात्मिकाम् शिवाम् कारण ब्रह्म रूपाम् ताम् माया शबल विग्रहाम् इत्थम् राजन्मया प्रोक्तम् मणिद्वीपम् महत्तरम् न सूर्यचन्द्रौ नो विद्युत्कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यंशो नापि ते समाः क्वचित् विद्रुमसङ्काशम् क्वचिन्मरकतच्छवि विद्युद्भानुसमच्छायम् मध्य सूर्यसमम् क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततम् क्वचित् सिन्दूरनीलेन्द्रम् माणिक्यसदृशच्छवि हरिसारमहागर्भ दगद्दगितदिग्दटम् कान्त्यादावानलसमम् तप्तकाञ्चनसन्निभम् क्वचिच्चन्द्रोबलोत्कारम् सूर्योत्कारम् च कुत्रचित् रत्नशृङ्गिसमायुक्तम् रत्नप्राकारगोपुरम् रत्नपत्रैरत्नवलैर्वृक्षैश्च परिमण्डितम् नृत्यन्मयूरसङ्कैश्च कपोतरणितोज्ज्वलम् कोकिलाकाकलीलापैः शुकलापैश्च शोभितम् सुरम्यरमणीयाम्बुलक्षावधिसरोवृतम् तन्मध्यभागविलसत् विकचत् सुगन्धिभिः समन्तात्तु वासितम् शतयोजनम् मन्दमारुतसम्भिन्न चलद्रुमसमाकुलम् चिन्तामणिसमूहानाम् ज्योतिषा वितताम्बरम् रत्नप्रभाभिरभितो दगद्दगितदिग्तटम् वृक्षव्रातमहागन्ध वातव्रातसपूरितम् धूपधूपायितम् राजन्मणिदीपायुतोज्ज्वलम् मणिजालकसच्चित्र तरलोदरकान्तिभिः दिङ्मोहजनकम् चैतत् दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञताया सर्वायास्तेजसश्चाखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलायादयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे तेऽत्रैवान्तर्भवन्ति इति ते वर्णितम् राजन्मणिद्वीपम् महत्तरम् महादेव्याः परम् स्थानम् सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वपापम् विनश्यति
प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति। अध्याय पञ्चकम् त्वेदत् पठेन्नित्यम् समाहितः भूतप्रेतपिशाचादि बाधा तत्र भवेन्न हि। नवीनगृहनिर्माणे वास्तु यागे तदैव च पठितव्यम् प्रयत्नेन कल्याणम् तेन जायते।